स्वागतं सर्वेषामेव अत्र भवतां ईपीजी पाठशालायाम्। अहं सदाशिवकुमारद्विवेदी काशीहिन्दुविश्वविद्यालयस्य कलासंकायान्तर्गते संस्कृतविभागे साहित्यस्य प्राध्यापकोऽस्मि। इदानीं प्रवर्तते आचार्यस्य दण्डिनः काव्यादर्शमाश्रित्य पाठः। काव्यादर्शस्य प्रथमपरिच्छेदे अत्र पाठ्यक्रमे विनिर्धारितोऽस्ति। एष काव्यादर्शस्य षष्ठः पाठः वर्तते। इतः पूर्वं पञ्चमपाठे अस्माभिः 10 काव्यगुणाः उल्लिखिताः। तत्र श्लेषः, प्रसादः, समता इत्येतेषां त्रयाणां काव्यगुणानां लक्षणोदाहरणानि अस्माभिः उपस्थापितानि। एते सर्वेपि काव्यगुणाः वैदर्भगौडीययोः मार्गयोः नियामकाः भवन्ति। एतेषु काव्यगुणेषु केचन शब्दाश्रिताः भवन्ति, केचन अर्थाश्रिताः भवन्ति। किन्तु एतेषां मध्ये एकः काव्यगुणः माधुर्यमिति शब्दार्थोभय आश्रितः। अस्मिन् पाठे माधुर्यगुणस्यैव लक्षणं, तस्य भेदप्रभेदाः, उदाहरणानि च प्रस्तूयन्ते। अतः सम्पूर्णोऽप्येष पाठः माधुर्यगुणस्य विवेचनाय इदानीम् अत्र प्रस्तूयते। माधुर्यं शब्दाश्रितमपि भवति, अर्थाश्रितमपि भवति। एवञ्च अस्य अनेके प्रकाराः आचार्येण अत्र विस्तरेण विवेचिताः सन्ति। पाठेऽस्मिन् माधुर्यम् एक एव गुणः अत्र अस्माभिः उपस्थाप्यते। माधुर्यगुणः। वैदर्भगौडीयमार्गयोः नियामकाः 10 काव्यगुणाः आचार्येण काव्यादर्शे समाख्याताः सन्ति। एतेषु चतुर्थः काव्यगुणः माधुर्यं लक्ष्यते एवं। मधुरं रसवद्वाची वस्तुन्यपि रसस्थितिः येन माद्यन्ति धीमन्तो मधुनेव मधुव्रताः। रसवत् रससमन्वितं सरसं वा वाक्यं काव्यवर्त्मनि माधुर्यगुणोपेतं भवति। माधुर्यगुणस्यास्य अवस्थितिः वाचि शब्दे वस्तुनि अर्थे चापि भवति। यतो हि उभयत्रापि रसस्थितिः रसाभिव्यञ्जकता प्राप्यते। अनेन रसेन धीमन्तस्य हृदयाः बुद्धिमन्तस्तथा माद्यन्ति आनन्दातिशयेन हृष्टा भवन्ति। यथा मधुव्रताः भ्रमराः मधुना पुष्परसेन माद्यन्ति मत्ताः भवन्ति। इत्थं माधुर्यं द्विविधं भवति, शब्दाश्रितम् अर्थाश्रितं च। आचार्यस्यास्य मते रसवद् रसयुक्तो रसप्रतिपादको वा वाक्यविन्यासः मधुरं माधुर्यगुणोपेतं भवति। अनेन माधुर्यमेव रसः इति पर्यायेण प्रतिपाद्यते। साहित्यशास्त्रपरम्परायां यद्यपि परम्परया गुणादिभिः रसस्य उपकारकता सर्वैरप्यालङ्कारिकैः स्वीकृतास्ति, तथापि न केनापि गुणस्य रसात्मकत्वम् अङ्गीकृतम्। परम्परायाम् आलङ्कारिकाः रसाश्रयत्वेन काव्यगुणान् लक्षयन्ति, न पुनः दण्डिवत् रसात्मकत्वेन। पूर्वपक्षिणां प्रश्नस्यास्य समाधानं विधीयते आचार्येण वाची वस्तुन्यपि रसस्थितिः इत्युक्त्वा। वाची इत्येतत् सप्तम्यन्तं पदं वाक्यघटिकीभूतानां तत्तद् वर्णसमासरीत्यादीनां वाचकत्वेनोपादीयते। वस्तुनि इत्येतत् सप्तम्यन्तं पदं प्रतिपाद्यानां तत्तदर्थविशेषाणां निरूपकमस्ति। अर्थपदेनात्र काव्यमात्रैकलभ्या अतएव अलौकिका भावात्मकाः तत्तद्रसानाम् अभिव्यञ्जका विभावानुभावव्यविचारे स्थायी सात्विकाः पञ्चप्रकाराः भावाः गृह्यन्ते। सर्वेष्वपि एतेषु रसाभिव्यञ्जकत्वं भवत्येव। उक्तञ्चास्ति भरतमुनिना व्यक्तस्तैर्विभावाद्यैः स्थायी भावो रसस्मृतः। इत्थं कारिकायाः पूर्वार्धस्य तत्त्वभूतोऽर्थः वर्तते यद् रसव्यञ्जकैः विशिष्टैः वर्णैः विरचितायाः वाण्याः रसाभिव्यञ्जकस्य अर्थस्य च माधुर्यगुणान्वितता भवत्येव। माधुर्यगुणान्वितया रचनया धीमन्तः माद्यन्ति। सैषा रचना सहृदयानां चेतसि आनन्दातिशयं जनयति। आह्लादस्य स्वरूपं विशदयितुं
अत्रोपमान रूपेण उपस्थाप्यते आचार्येणानेन मधुपानां पुष्परसपानेन जायमाना वृत्तिः। एतन्मते यथा मधुकरा उद्यानेषु पुष्परसपानेन माद्यन्ति मत्ताः भवन्ति तथैव सहृदयाः माद्यन्ति काव्यार्थानुशीलनेन चमत्कारापरपर्यायं लोकोत्तरम् आनन्दम् अनुभवन्ति। आचार्यदण्डिना प्रतिपादितं माधुर्यगुणस्य लक्षणं परम्परया अनुमोदितं परवर्तिभिश्चानुसृतं प्रतिभाति। परम्परायां पूर्ववर्ती आचार्यो भरतमुनिः माधुर्यम् एवं लक्षयति नाट्यशास्त्रे। बहुशो यच्छ्रुतं काव्यम् उक्तं वापि पुनः पुनः नोद्वेजयति तस्माद्धि तन्माधुर्यमुदाहृतं। भामहाचार्यमते श्रव्यं नातिसमस्तार्थं काव्यं मधुरमिष्यते। वामनाचार्यमते पृथक्पदत्वं माधुर्यं या पृथक्पदता वाक्ये तन्माधुर्यमिति स्मृतम्। मम्मटाचार्यमते आह्लादकत्वं माधुर्यं शृङ्गारे ऋतिकारणं करुणे विप्रलम्बे तच्छान्ते चातिशयान्वितम्। इदानीं शब्दाश्रितं माधुर्यं निरूप्यते। वैदर्भमार्गे शब्दाश्रितं माधुर्यं। माधुर्यं रसवत्तया जन्यते। शब्दगताम् इमां माधुर्यजनिकां श्रुत्यनुप्रासवतीं वैदर्भमार्गान्वितां रसवत्तां लक्ष्यति यया कयापि श्रुत्या यत्समानमनुभूयते तद्रूपा हि पदासक्तिः सानुप्रासा रसावहा। श्रुत्यनुप्रासेन जायमाना पदासक्तिरूपा रसवत्ता अत्र लक्षितास्ति। श्रुत्यनुप्रासे आवृत्तानां वर्णानां मध्ये कण्ठताल्वाद्युच्चारणस्थानगतं साम्यं भवति। एकेनैव उच्चारणस्थानेन उच्चरितानां वर्णानामत्र आवृत्तिर्भवति। कस्यामपि काव्यरचनायाम् एतादृशी पदानामासक्तिः सामीप्येन अवस्थितिः श्रुतिसुभगतारूपं श्रुत्यनुप्रासं जनयति। सा च श्रुतिसुभगता रसावहा रसपरिपोषिका भवति। काव्यबन्धे प्रयुक्तानां वर्णानाम् उच्चारणस्थानस्य समानतया जायमानो यश्रुत्यनुप्रासः तेन सिद्धिं लभते वर्णगता रसवत्ता। वर्णानां रसानुकूलः न्यासः तेन सहितः वर्णानां विन्यासः सानुप्रासः उच्यते। एतादृशी या पदासक्तिः पदानां समीपता सा रसप्रतीतिकारकतया शब्दाश्रितमाधुर्यगुणाभिव्यञ्जिका भवति। एतादृशीं श्रुत्यनुप्रासजनितां वैदर्भमार्गे व्यवहृतां पदासक्तिम् उदाहरत्येवम् आचार्योऽसौ। एष राजा यदा लक्ष्मीं प्राप्तवान् ब्राह्मणप्रियः तदा प्रभृतिधर्मस्य लोकेऽस्मिन्नुत्सवोऽभवत्। पद्येऽस्मिन् श्रुत्यनुप्रासजनिता पदानाम् आसक्तिः रसोत्पादिका वर्तते। शकाररेफौ मूर्धन्यौ जकारयकारौ तालव्यौ दकारलकारौ दन्त्यौ एते समानोच्चारणस्थानजनिताः वर्णाः अत्र प्रथमपादे प्रयुक्ताः सन्ति। एवञ्च द्वितीयपादे रकार णकारौ मूर्धन्यौ पकार मकारौ औष्ठ्यौ तृतीयपादे तकार दकारौ तकार धकारौ च दन्त्यौ यकार भकारौ औष्ठ्यौ नकार तकारौ दन्त्यौ इत्येते वर्णाः समानेन उच्चारणस्थानेन उच्चरिताः सन्ति। अतः वर्णेषु उच्चारणस्थानसाम्यात् पद्येऽस्मिन् स्थितः श्रुत्यनुप्रासः प्रजायां धार्मिकराजर्षिविषयकस्य रतिभावस्य पोषकोऽस्ति। इत्थमत्र श्रुत्यनुप्रासजनिता पदानां समीपता प्रकृतरसपरिपोषिका वर्तते। तेन च इयं रचना माधुर्यगुणेन समन्विता इति सिद्धान्तः। इत्थं वैदर्भाः श्रुत्यनुप्रासेन जायमानायां रसवत्तायां शब्दाश्रितं माधुर्यगुणं स्वीकुर्वन्ति। गौडमार्गे शब्दाश्रितं माधुर्यम्। एतादृशी श्रुत्यनुप्रासान्विता पदानाम् अविलम्बेनोच्चारणरूपा पदासक्तिः वैदर्भमार्गानुयायिभिः आद्रियते न पुनः गौडमार्गानुयायिभिः इत्येतत् प्रतिपादयति आचार्योऽसौ कारिकया अनया। इतीयं नाद्रितं गौडैः अनुप्रासस्तु तत्प्रियः अनुप्रासादपि प्रायो वैदर्भैरिदमिष्यते। वैदर्भमार्गानुयायिभिः स्वीकृतं श्रुत्यनुप्रासघटितं रसावहं पूर्वमुदाहरणं गौडैः माधुर्यगुणान्वितत्वेन नाद्रियते। गौडानां मते समानश्रुतिजनिताः वर्णाः रसोपकारका न भवन्ति, अतएव माधुर्यजनकाः न भवन्ति। गौडानां प्रियो वर्तते
वैदर्भमार्गानुयायिभिः स्वीकृतं श्रुत्यनुप्रासघटितं रसावहं पूर्वमुदाहरणं गौडैः माधुर्यगुणान्वितत्वेन नाद्रियते। गौडानां मते समानश्रुतिजनिताः वर्णाः रसोपकारका न भवन्ति, अत एव माधुर्यजनकाः न भवन्ति। गौडानां प्रियो वर्तते वर्णावृत्तिगतः अनुप्रासालङ्कारः। आचार्येण एष आगामिन्यां कारिकायाम् उदाहृतोऽस्ति। वैदर्भसम्मतम् उच्चारणस्थानगतं श्रुतिसाम्यमेतत् नानुमोदयन्ति गौडीयाः। एते पुनः सदिशवर्णानाम् उच्चारणम् अनुमोदयन्ति शब्दाश्रित माधुर्य गुणाभिव्यञ्जकत्वेन। इत्थं गौडाः वर्णावृत्तिजनितं वृत्त्यनुप्रासमेव रसावहं स्वीकुर्वन्ति, न पुनः श्रुतिसाम्याज्जायमानं श्रुत्यनुप्रासम्। आचार्यो दण्डी कारिकाया अस्याः उत्तरार्धे वैदर्भाणां मतं पुनः उपस्थापयति यद् वैदर्भाः अनुप्रासात् अपि वर्णानुप्रासरूपात् वृत्त्यनुप्रासादपि श्रुत्यनुप्रासयुक्तं काव्यं रसावहत्वेन बहुमन्यन्ते। प्रायः इत्यस्य पदप्रयोगेण अभिव्यज्यते यत् श्रुत्यनुप्रासं प्रति अत्यादरं दर्शितवन्तः वैदर्भाः शैथिल्यपारुष्यादिदोषवर्जितं गौडीयैः स्वीकृतं वृत्त्यनुप्रासमपि काव्यवन्दे चमत्कारावहं रसावहं वा स्वीकुर्वन्ति। अत एव वैदर्भाः श्रुत्यनुप्रासे श्रद्धावन्तोऽपि वृत्त्यनुप्रासं न तिरस्कुर्वन्ति। गौडीयाः पुनः श्रुत्यनुप्रासमनादृत्य वर्णावृत्त्यात्मके वृत्त्यनुप्रासमात्रे बद्धादरा भवन्ति चमत्कारजनकतावच्छेदकत्वात्। गौडमार्गानुयायिभिः स्वीकृतं माधुर्यावहं वर्णावृत्तिरूपं श्रुत्यनुप्रासं पदावृत्तिजनितं च द्विधा विभज्य लक्षयति आचार्योऽसौ एवं। वर्णावृत्तिरनुप्रासः पादेषु पदेषु च पूर्वानुभवसंस्कार बोधनी यद्यदूरता। गौडीयाः वर्णानां स्वरसहितानां व्यञ्जनानाम् आवृत्तिं पुनः पुनः उच्चारणरूपां वर्णावृत्तिं माधुर्यगुणाभिव्यञ्जकं स्वीकुर्वन्ति। गौडीयाः वर्णानां स्वरसहितानां व्यञ्जनानाम् आवृत्तिं पुनः पुनः उच्चारणरूपां वर्णावृत्तिं माधुर्यगुणाभिव्यञ्जकां स्वीकुर्वन्ति। वर्णावृत्तिपदेनात्र वर्णस्य वर्णयोः वर्णानां वा आवृत्तिः गृह्यते। वर्णसाम्येनात्र व्यञ्जनानां साम्यम् अभीप्सितमस्ति, यतो हि स्वरमात्रसाम्ये नोपजन्यते काव्यबन्धे कश्चन चमत्कारः। पादेषु पदेषु वर्णावृत्तेः स्वरूपम् आचार्योऽसौ विशदयति पूर्वानुभवसंस्कारबोधिनी यद्यदूरता इत्येवम् उक्त्वा। पूर्वानुभवसंस्कारबोधो हि नाम पूर्वमुच्चारितस्य वर्णस्य यः अनुभवः श्रावणप्रत्यक्षजन्यसंस्कारविशेषः भावनाविशेषो वा तस्य बोधनी उद्बोधिका तादृशी अदूरता वर्णानां निकटस्थितिः यदि स्यात् तर्हि वर्णावृत्तिजनितः कश्चन काव्यत्वनियामकः चमत्कारः सहृदयानां चेतसि जन्यते। अदूरता नाम आवृत्तानां वर्णानाम् अव्यवधानेन अवस्थितिः। द्वित्रवर्णव्यवधानं सहते एषा वर्णावृत्तिः, न पुनः बहूनां वर्णानां व्यवधानबाहुल्येन पूर्वोच्चारितस्य सदिशवर्णस्य संस्कारः नोद्बुध्यते। तेन च नोत्पद्यते वर्णसाम्ये अलङ्कारत्वनियामिका कापि चमत्कृतिः। गौडमार्गे माधुर्यावहः पादगतवर्णानुप्रासः। गौडीयैः अनुमोदितं पादगतवर्णानुप्रासालङ्कारमुदाहरति आचार्योऽसौ एवं। चन्द्रे शरन्निशोत्तंशे कुन्दस्तबकसन्निभे इन्द्रनीलनिभं लक्ष्म सन्दधात्यलिनः श्रियम्। चन्द्रे लक्ष्म अलिनः भ्रमरस्य श्रियं सन्दधाति। चन्द्रोऽसौ कुन्दपुष्पाणां स्तबकः तत्सदृशो वर्तते। विभ्रमशब्दः एवञ्च शरत्कालीना या निशा रात्रिः तस्याः उत्तंसवत् शोभावाचकः। शिरोभूषणवद् आभाति एतादृशे चन्द्रे इन्द्रनीलनिभः इन्द्रनीलमणिसदृशः यल्लक्ष्म कलङ्कः सः नीलवर्णाञ्चितस्य कस्यापि भ्रमरस्य शोभां सन्दधाति बिभ्रतीत्यर्थः। उदाहरणेऽस्मिन् चतुर्ष्वपि पादेषु प्रयुक्तेषु चन्द्र कुन्द इन्द सन्द इत्येतेषु शब्देषु क्रमेण वर्तते वृत्त्यनुप्रासस्य नियामिका
नकारतकारयोः आवृत्तिः। गौडमार्गे माधुर्यावहः पदगतवर्णानुप्रासः। पादगतमनुप्रासमुदाहृत्य आचार्यो दण्डी सम्प्रति वैदर्भैः गौडीयैश्च आम्नातं पदगतं वृत्तनुप्रासमुदाहरति। तद्यथा चारुचन्द्रमसं भीरु बिम्बं पश्यैतदम्बरे मन्मनो मन्मथाक्रान्तं निर्दयं हन्तुमुद्यतं। हे भीरु, अम्बरे चारु मनोहरम् एतच्चान्द्रमसं बिम्बं चन्द्रमण्डलम् अम्बरे आकाशे पश्य। पद्येऽस्मिन् प्रथमचरणे चकारस्य चारुचन्द्रमसम् इत्यनयोः पदयोरावृत्तिः, रु इत्यस्य चारु भीरु इत्युभयत्र आवृत्तिः, मकारबकारयोः बिम्बम् अम्बरे इत्यत्र आवृत्तिः, मकारनकारयोः मन्मनो मन्मथ इत्यत्र आवृत्तिः, पदगतानुप्रास साधिका वर्तते। अदूरश्रुतिजन्यः एतादृशः पदगतो अनुप्रासः वैदर्भगौडीययोः मान्यः, तद्विपरीतः अमान्य इत्येव प्रतिपादयति आचार्यः। एवम् इत्यनुप्रासमिच्छन्ति नातिदूरान्तरश्रुतिं न तु रामामुखाम्भोज सदृशश्चन्द्रमा इति पूर्वपद्य उदाहरितां न अतिदूरम् अत्यन्तं दूरम् अन्तरं व्यवधानं यस्याः स्यात् तथाविधाया वर्णानां श्रुतिः तां नातिदूरान्तरश्रुतिजन्यम् अनुप्रासं वैदर्भमार्गानुयायिनः गौडमार्गानुयायिनश्च बहुमन्यन्ते। अत्र समीपवर्तिनां वर्णानां श्रुतिजन्यं साम्यं चमत्कारकारकं भवति। वैदर्भेषु माधुर्यापकर्षकः अनुप्रासदोषः। सत्यपि वृत्तनुप्रासश्रुत्यनुप्रासयोः वैदर्भाः नानुमोदयन्ति बन्धपारुष्येण शैथिल्यदोषेण च ग्रस्तं काव्यबन्धं माधुर्यगुणोपेतं। स्मरः खरः कलक्कान्तः कायः कोपश्च न कृशः च्युतो मानोऽधिको रागो मोहो जातो सवो गताः इत्यादि बन्धपारुष्यं शैथिल्यं च नियच्छति। अतो नैव मनुप्रासं दाक्षिणात्याः प्रयुञ्जते। अत्र प्रथमचरणे रेफककारयोः द्वितीये च ककाराणाञ्च आवृत्त्या वृत्तनुप्रासः वर्तते। तृतीयचतुर्थयोश्चरणयोः दन्तस्थानिनां वर्णानां निवेशात् श्रुत्यनुप्रासो जन्यते। आचार्यमते दाक्षिणात्याः वैदर्भाः आमनन्ति इत्येतादृशप्रयोगः बन्धपारुष्यं शैथिल्यं चेति काव्यदोषद्वयं नियच्छति। अतः एतादृशः प्रयोगः काव्यबन्धे वैदर्भमार्गानुयायिभिः नानुमोद्यते। अत्र प्रथमार्धे विसर्गबाहुल्याद् बन्धपारुष्यं वर्तते। उक्तञ्च विसर्गादीनां पारुष्यम् अनुस्वारविसर्गौ तु पारुष्याय निरन्तरौ इति। परुषवर्णजनितमपि पारुष्यम् अत्रास्ति। परुषवर्णाः सन्ति रि लृ स्वरौ वर्गस्य द्वितीयः तृतीयः चतुर्थश्च वर्णाः श ख स ह इत्येते ऊष्ववर्णाः अनुस्वारविसर्गौ संयुक्ताश्च। अत्र रि ख श ध ग ह ज इत्येतेषां पुरुषवर्णानां प्रयोगेण संयुक्ताक्षराणां विसर्गस्य च बाहुल्येन माधुर्यगुणापकर्षकं पारुष्यमुपजायते। अतः नैतद्ग्राह्यं वैदर्भमार्गे। अत्र उत्तरार्धे संयुक्ताक्षराणां विसर्गादीनाम् अभावात् शिथिलता दोषान्वितोऽस्ति काव्यबन्धः। शैथिल्यं श्लेषगुणापकर्षकं भवतीति अत्रैव पूर्वं प्रतिपादितमस्ति। शिथिलतादोषेण वैदर्भमार्गे अग्राह्यमेवास्ति एतादृशः काव्यबन्धः। शिथिलतादोषः अल्पप्राणोक्षरोत्तरः जायते, अर्थात् अत्र केवलम् अल्पप्राणानां वर्णानां प्रयोगः विधीयते। गौडीयाः पुनः एतद्विपरीतं केवलम् अनुप्रासलोभेन सदोषमप्येतादृशं काव्यबन्धं सहृदयानाम् आवर्जनाय अङ्गीकुर्वन्ति। वैदर्भाः यद्यपि श्रुत्यनुप्रासे बद्धाधराः वृत्तनुप्रासेऽपि अमत्सरिणः, तथापि दोषद्वययुक्तामेनां रचनां माधुर्यगुणाभिव्यञ्जिकां नाङ्गीकुर्वन्ति। यमकालङ्कारः नैकान्ततः माधुर्यावहः। माधुर्यावहम् अनुप्रासमुदाहृत्य आचार्योऽसौ सम्प्रति अनुप्राससजातीयमपि यमकालङ्कारं नैकान्ततया माधुर्यावहं निर्दिशति। एवम् आवृत्तिं वर्णसङ्घात गोचरां यमकं विदुः तत्तु नैकान्तमधुरम् अतः पश्चाद्विधास्यते। वर्णसमूहस्य आवृत्तिः यमकं विनिगद्यते। अत्र आवृत्तिः यथानुपूर्विकाणां
स्वरसहितव्यञ्जनानाम् अपेक्ष्यते। स्वररहितकेवलव्यञ्जनानाम् आवृत्तिः अनुप्रासालङ्कारस्य साधिका भवति न पुनः यमकालङ्कारस्य। आचार्यमते यमकालङ्कारोऽसौ एकान्तमधुरं न भवति, अतएव अग्राह्यम्। एकान्तमधुरं नाम सम्पूर्णतया सर्वावस्थासु च माधुर्यगुणाभिव्यञ्जकम्। यमकालङ्कारान्वितायां रचनायाम् अर्थानुसन्धानजनितया व्यञ्जकतया प्रायेण रसप्रतीतिर्विलम्बेन जायते। अतः यमकालङ्कारः न सर्वदा रसोपकारकः। अनुप्रासः पुनः अर्थानुसन्धाने व्यग्रतायाः अभावः। अनुप्रासे पुनः अर्थानुसन्धाने व्यग्रतायाः अभावात् श्रुतिमात्रेण काव्यबन्धम् अलङ्कुर्वन् रसं पुष्णाति। अनुप्रासः पुनः अर्थानुसन्धाने व्यग्रतायाः अभावात् श्रुतिमात्रेण काव्यबन्धम् अलङ्कुर्वन् रसं पुष्णाति। अतः तत्र माधुर्यं सर्वावस्थासु भवत्येव। इत्थं यमके माधुर्यं भवति, किन्तु न पुनः अनुप्रासवद् विपुलम्। अर्थाश्रितं माधुर्यं। माधुर्यप्रतिबन्धकः ग्राम्यता दोषः। मधुरं रसवद्वाची वस्तुन्यपि रसस्थितिः। एवम् उद्देश्यक्रमेण वाची इत्यनेन निर्दिष्टं शब्दगतं माधुर्यं निरूप्य वस्तुन्यपि इत्यनेन निर्दिष्टम् अर्थगतं माधुर्यं विवेचयति आचार्यः। कामं सर्वोऽप्यलङ्कारो रसमर्थे निषिञ्चति, तथाप्यग्राम्यतैवेनं भारं वहति भूयसा। आचार्यमते यद्यपि सर्वोऽपि शब्दगतः अर्थगतः उभयनिष्ठश्च अनुप्रासोपमालङ्कारवर्गः अर्थे विषयवस्तुनि वाच्यलक्ष्यव्यङ्ग्यस्वरूपे अर्थे वा कामं पर्याप्तं रसं माधुर्यावहं चमत्कारातिशयं निषञ्चति, स्वाश्रयभूते अर्थे रसव्यञ्जकताम् उत्कर्षयति, तथापि वक्ष्यमाणा अग्राम्यता ग्राम्यः प्राकृतजनव्यवहारः तद्भिन्नः अग्राम्यः तस्य अभावः तत्ता इति अग्राम्यता विदग्धानां समुदाचारः भूयसा अलङ्काराद्यपेक्षया बाहुल्येन एवं रसनिषेकरूपं भारं दायित्वं वहति धारयतीत्यर्थः। अर्धगतमाधुर्यापकर्षका ग्राम्यता अवैदग्ध्येन अर्थेन असभ्यार्थनिबन्धनेन विरीडादिव्यञ्जकाश्लीनेन अर्थेन चोपजन्यते। आचार्यमते अलङ्काराः यथा कथञ्चित् रसं परिपोषयन्ति। औचित्यान्विता अग्राम्यता पुनः बाहुल्येन रसोपकारिका भवत्येव। तेनैव क्वचिन्निरलङ्कारस्यापि वस्तुनः रसोपकारकता सिद्ध्यति। इत्थम् अर्धगतं माधुर्यम् अलङ्कारादीनां प्रयोगेण तथा न निष्पद्यते यथा अर्धगतानौचित्यनिवारणस्वरूपया अग्राम्यतया इत्यर्थः। अर्थाश्रिता ग्राम्यता न रसावहा। अर्थनिष्ठा अग्राम्यता रसोपकारिका माधुर्यावहा च भवतीति प्रतिपाद्य तत्प्रतिबन्धकं ग्राम्यत्वं निरूपयति आचार्यः। एवं कन्ये कामयमानं मां न त्वं कामयसे कथम् इति ग्राम्योऽयमर्थात्मा वैरस्याय प्रकल्पते। कामयमानं कामाभिलाषेण युक्तं मां कथं न कामयसे, उपभोक्तुं कथं न वाञ्छसि इत्यत्र सुरताभिलाषरूपस्यार्थस्य वाच्यतया प्रकाशनेन ग्राम्यतायाः साधकम् अनौचित्यमेव जन्यते। अत्र कन्ये इति सम्बोधनपदं वैरस्योत्पादकत्वेन अनुचितमेवास्ति। सुरताभिलाषस्य व्यञ्जनया प्रकाशनं कामिनीकुचकलशवत् रसपरिपोषकं भवति। अत्राभिव्यञ्जकः अर्थः वक्तृगतम् अवैदग्ध्यं प्रकाशयति। अनेन विप्रलम्भशृङ्गारः न परिपुष्यते। अतएव एतादृशः काव्यार्थप्रतिपादको बन्धः न माधुर्यगुणान्वितो भवति। माधुर्यं रसवत् इत्यस्ति आचार्यस्य पूर्वकृतः घोषः, तं नानुसरत्यसौ अनौचित्यान्वितः अर्थः ग्राम्यत्वेन दूषितत्वात्। सुरताभिलाषरूपोऽर्थः स्पष्टम् एवम् अभिधीयमानः वैरस्याय एव भवति, अग्राम्यत्वात् लज्जाकरत्वाच्च। अतएव रसापकर्षकत्वादर्थगतं ग्राम्यत्वं सर्वथा कविभिः परिहर्तव्यम्। अर्थगतग्राम्यता परिहारः। कामं कन्दर्पचाण्डालो मयि वामाक्षिनिर्दयः त्वयि निर्मत्सरोदिष्टेत्यग्राम्योऽर्थो रसावहः। अत्र वामाक्षि इत्यनेन सम्बोधनेन नायकस्य अभिप्रेतार्थसम्पादनानुकूलवैदग्ध्यं प्रकटीभवति। कन्दर्पे चाण्डालारोपेण तस्य प्रखरवेदनाप्रदत्वम् अभिव्यज्यते, स्वस्य च दुःखातिरेकः। कामस्य निर्दयतायां सत्यामपि अहं यथा कथञ्चित्
जीवितं धारयामीत्यर्थः अत्र प्रकामम् अभिव्यज्यते। नायिकायाः विषये पुनः सोऽसौ कन्दर्पचाण्डालः मम सौभाग्यात् मत्सदृशदुःखप्रदाता नास्ति इत्यत्र शिष्टैः अनुमोदिता अग्राम्यता स्पष्टं प्रकाशते। शब्दगता ग्राम्यता माधुर्यगुणस्य प्रतिबन्धकम् अर्थगतं ग्राम्यत्वं प्रतिपाद्य सम्प्रति आचार्यो दण्डी शब्दगतं माधुर्यप्रतिबन्धकं ग्राम्यत्वं निरूपयति एवं। शब्देऽपि ग्राम्यतास्त्येव सा सभ्येतरकीर्तनात् यथा यकारादिपदं रत्युत्सवनिरूपणे। सभायाम् उच्चारणयोग्यं साधुसभ्यं भवति, तस्मादितरद्भवति असभ्यं, तदेतत् ग्राम्यजनमात्रव्यवहृतं भवति। सभ्येतरस्यास्य पदस्य कीर्तनात् प्रयोगात् ग्राम्यता शब्देऽपि भवति। यथा रत्युत्सवरूपस्य संभोगशृङ्गारस्य वर्णनप्रसङ्गे यकारादिपदप्रयोगः असभ्यार्थनिष्पादकत्वात् ग्राम्यं भवति। तेन संभोगशृङ्गारः पुष्टिं न आयाति न च भवति पदयोजनैषा माधुर्यगुणावहा। यकारादीनां पदानां संभोगशृङ्गारवर्णने ग्राम्यत्वं भवति, यतो हि यभ मैथुनेत्यादिभिः निष्पन्नं यभस्व याभ यभनादिकं पदजातं ग्राम्यतामेव अभिव्यञ्जयति। प्रयोक्तुः श्रोतुश्च लज्जाम् उद्बोधयन् रसास्वादमाधुर्यं बाधते। सुरत निधुवनादीनां तद्वाचकानां पदानां शिष्टैः आदृतत्वात् तत्प्रयोगे न ग्राम्यतापत्तिः। पदसन्धानगता ग्राम्यता आचार्यो दण्डी विशिष्टपदगतां ग्राम्यतां निरूप्य इदानीं पदसन्धानवृत्तिरूपां वाक्यार्थविशेषसङ्केतितां तां लक्षयत्येवं। पदसन्धानवृत्त्या वा वाक्यार्थत्वेन वा पुनः दुष्प्रतीतिकरं ग्राम्यं यथा या भवतः प्रिया। अत्र पदसन्धानवृत्तिरूपः वाक्यार्थः व्यञ्जनया प्रतीतस्य ग्राम्यार्थस्य प्रतीतिं जनयति। तदुदाहरणं प्रस्तूयते आचार्येण कारिकायाः तुरीयांशे या भवतः प्रिया इत्येवम्। अत्र वाच्यमुखेन या ते प्रियास्ति इति शिष्टार्थप्रतीतिपथमायाति। विदग्धतया विचारणायां पुनः या भवतः इत्येष अश्लीलार्थः बुद्धिपथम् आरोहति। याभ मैथुने इत्यस्मात् भावे घय भूमार्थे मतुप् प्रत्ययोश्च विधानेन या भवतः इत्यस्य निष्पत्तिर्भवति। अनेन ग्राम्यप्रयोगेण सततमैथुनानुरक्तस्य तव प्रिया त्वां मैथुनसाधनेन प्रीणयतीति असभ्यार्थो निष्पद्यते। अश्लीलार्थप्रतिपादनेन एतादृशप्रयोगः सभ्यानां मनसि व्रीडामेव जनयति। अतः ग्राम्यत्वदोषयुक्तत्वाद् रसानुगुणत्वं नैव साधयति, तेन च न भवति क्वचिदपि माधुर्यावहः। अत्र पूर्वपक्षिणः कथयन्ति यत् पूर्वस्मिन् उदाहरणे आचार्येण यब्धातुनिष्पन्नानां पदानां ग्राम्यत्वं प्रतिपादितमस्ति, तर्हि किमर्थम् अत्रापि तद्धातुनिष्पन्नस्य सदोषता? आचार्यमते उभयत्राप्यस्ति वैलक्षण्यं। पूर्वस्यां कारिकायाम् अभिधावृत्त्या असभ्यार्थोपस्थापकस्य स्वतन्त्रपदस्य शब्दग्राम्यत्वमासीत्। अस्यां पुनः मुख्यार्थस्य प्रतीत्यनन्तरं वाक्यार्थविचारणायां व्यञ्जनया अश्लीलार्थस्य ज्ञानं भवति। अतः न द्वयोः स्वरूपैक्यं। वाक्यार्थगता ग्राम्यता पदसन्धानवृत्तिमूला ग्राम्यतानन्तरम् आचार्योऽसौ वाक्यनिष्ठां ग्राम्यताम् उदाहरत्येवं। खरं प्रहित्य विश्रान्तः पुरुषो वीर्यवानिति एव मादिन संशन्ति मार्गयोरुभयोरपि। खरं प्रहित्य इत्यादिभिः वाक्यैः अग्राम्यार्थः ग्राम्यार्थश्च द्वावपि अभिव्यज्येते। अग्राम्यार्थो यथा वीर्यवान् पराक्रमशाली पुरुषः दाशरथी रामः खरं तन्नामकं राक्षसं प्रहित्य विश्रान्तः विश्रान्तिं लभते। भगवतो रामस्य पराक्रमप्रतिपादकः प्रथमः प्राकरणिकोऽर्थः सर्वैरपि अनुमन्यते। वाक्यार्थविचारे कृते अत्र द्वितीयः अग्राम्यार्थोऽपि व्यञ्जनया वक्तादिवैलक्षण्येन प्रतीयते। तद्यथा वीर्यवान् शुक्रवान् उपचितशुक्रो वा पुरुषः कामुको युवा खरं गाढं यथा स्यात् तथा प्रहित्य मदनध्वजप्रहारं दत्त्वा विश्रान्तः विरतः सन् ग्लानिं प्राप्नोति। इत्थम् एकार्थप्रतिपादकानां पदानां प्रकरणादिभिः प्रस्तुतार्थस्य निश्चिते सति
वक्त्रादीनां वैशिष्ट्यात् आर्थिव्यञ्जनया अपरस्य असभ्यार्थस्य श्लेषालङ्कारमुखेन यत्र प्रतीतिर्भवति तत्र वाक्यार्थनिष्ठः ग्राम्यतादोषः रसापकर्षकत्वात् माधुर्यावहो न भवति। ग्राम्यतायाः अपवादः। वैदर्भगौडीययोः मार्गयोः वाक्यार्थगता ग्राम्यता कामं नाद्रियते, तथापि केचन शब्दाः व्यञ्जनया ग्राम्यार्थप्रतिपादकाः सन्तोपि शिष्टैः परिगृहीताः, अतः उभयत्रापि आद्रियन्ते। एते पदसन्धानवृत्तिमूलायाः ग्राम्यतायाः अपवादरूपाः सन्ति। तद्यथा भगिनी भगवत्यादि सर्वत्रैवानुमन्यते, विभक्तमिति माधुर्यम् उच्यते सुकुमारता। भगिनी भगवतीत्यादयः शब्दाः दुष्टार्थप्रतीतिकराः सन्तोपि सर्वत्र शास्त्रे काव्ये वैदर्भ्यादिषु रीतिषु लोकव्यवहारे अनुमन्यन्ते आद्रियन्ते। अतः शब्दाः एते योन्याद्यश्लीलार्थवाचकेन भगादिशब्देन घटिता अपि शिष्टपरिगृहीतत्वाद् वैरस्योत्पादकाः ग्राम्यदोषानुसन्धानपरा न भवन्ति। सरस्वतीकण्ठाभरणे सर्वत्रैवानुमन्यते इत्यस्य आचार्येण स्वीकृतस्य पदस्य अनुमोदनं भोजराजेनापि क्रियते शृङ्गारप्रकाशे संवीतपदप्रयोगेण। संवीतेषु गुप्तेषु लक्षितेषु च प्रयोगेषु ग्राम्यं न दुष्यति, दोषावहो भवतीति भोजराजः। संवीतपदेन अपुष्टतया अङ्गीकरणम् अदुष्टतया सर्वजनव्यवहृतत्वञ्च परिलक्ष्यते। गुप्तपदेन प्रसिद्धार्थेन तिरोहितस्य अप्रसिद्धार्थस्य गोपनम् अभिव्यज्यते। लक्षितपदेन लक्षणया अप्रसिद्धार्थस्य प्रतीतिः प्रतिपाद्यते। इत्थं भगिनी भगवत्यादयो शब्दाः पुष्टार्थे सर्वजनव्यवहृतत्वात् असभ्यस्य अपुष्टार्थस्य व्यञ्जकाः न भवन्तीति आचार्यो दण्डी। इदानीं पाठस्यास्य सम्पूर्णस्यापि विषयस्य सङ्ग्रहः विधीयते। अस्मिन् पाठे माधुर्यगुणस्य विस्तरेण विवेचनमस्माभिः विहितं। माधुर्यं रसवत् वाचि वस्तुन्यपि रसस्थितिः इत्यस्ति आचार्यस्य सिद्धान्तः। यत्र कुत्रापि रसोपकारकता भवति तत्र माधुर्यगुणस्य स्थितिः। माधुर्यगुणोऽसौ शब्दाश्रितो भवति अर्थाश्रितश्च। शब्दाश्रितस्य माधुर्यस्य वैदर्भमार्गे भिन्नरूपता, शब्दाश्रितस्य माधुर्यस्य गौणमार्गे च भिन्नरूपता स्वीक्रियते। शब्दाश्रितं माधुर्यं श्रुत्यनुप्रासाश्रितं स्वीकुर्वन्ति वैदर्भमार्गानुयायिनः। गौडमार्गानुयायिनः एवं न मन्यन्ते। तेषां मते शब्दाश्रितं माधुर्यं वर्णानुप्रासेन वृत्त्यनुप्रासेन च जन्यते। श्रुत्यनुप्रासेन माधुर्यस्य रसोपकारकता न प्रमाणी भवति। श्रुत्यनुप्रासः रसोपकारकः तथा न यथा पुनः वर्णगतः अनुप्रासः। इत्थं वैदर्भैः स्वीकृतं माधुर्यं शब्दगतं माधुर्यं गौडीयाः नानुमोदन्ते। गौडीयैः स्वीकृतः वृत्त्यनुप्रासः द्विविधः भवति, पादगतः पदगतश्च। अत एव पादगत वृत्त्यनुप्रासजनितं माधुर्यं पृथक् रूपेण अत्र आचार्येण प्रतिपादितम्। अतः परम् आचार्योऽसौ बन्धपारुष्यम् एवञ्च शैथिल्यम् इत्येतद्दोषद्वयं प्रतिपादयति। बन्धपारुष्येण शैथिल्येन च माधुर्यस्य प्रतीतिर्बाधते। अत एव बन्धपारुष्यस्य शैथिल्यस्य च निराकरणम् अवश्यमेव करणीयम्। विकटवर्णानां प्रयोगेण अनुस्वारस्य विसर्गस्य च नैरन्तर्येण प्रयोगेण बन्धपारुष्यम् उपजन्यते। बन्धशैथिल्यं तत्र अल्पप्राणवर्णानां प्रयोगेण उपजन्यते। यस्यां रचनायां केवलम् अल्पप्राणवर्णानां प्रयोगः विधीयते तस्यां रचनायां बन्धशैथिल्यम् उपजन्यते। पूर्वं श्लेषगुणस्य प्रसङ्गे शैथिल्याभावः अस्माभिः विस्तरेण
विचारितोऽस्ति। अतः परं यमकालङ्कारे माधुर्याभिव्यक्तिर्न भवति, यतो हि यमकालङ्कारे अर्थानुसन्धानानन्तरं रसस्य व्यञ्जना भवति। अर्थानुसन्धानेन रसप्रतीतिः बाधते। अतएव अनुप्रासे अर्थानुसन्धानं विना यथा रसप्रतीतिर्भवति तथा पुनः यमकालङ्कारे नोपजायते। अतएव यमकालङ्कारस्य एकान्तिकतया रसस्य उपकारकता नोपजन्यते। अतएव यमकालङ्कारे सर्वत्र सर्वास्वपि अवस्थासु माधुर्यं नोपजन्यते। अतः परम् आचार्येण अत्र विचारितमस्ति अर्थाश्रितं माधुर्यम्। अर्थाश्रितं माधुर्यं ग्राम्यतादोषस्य परिहारेण उपजन्यते। आचार्योऽसौ कथयति यत् श्रुत्यनुप्रासेन वृत्तनुप्रासेन माधुर्यं तदा जन्यते यदा तत्र ग्राम्यतादोषस्य परिहारः स्यात्। ग्राम्यतादोषः अश्लीलपदानां प्रयोगेण उपजन्यते, व्रीडादिजनकानां प्रयोगेण उपजन्यते। अतएव यावत् प्रभृति एतादृशानां पदानां प्रयोगः न परिहीयते तावत् प्रभृति माधुर्यस्य अभिव्यक्तिर्न भवति। केवलम् अनुप्रासस्य प्रयोगेन यथा कथञ्चित् माधुर्यम् उपजन्यते, किन्तु ग्राम्यतायाः निवारणेन सर्वत्रैव निरलङ्कारायामपि रचनायां माधुर्यम् उपजन्यते। ग्राम्यतायाः अनेके प्रकाराः आचार्येण अत्र विवेचिताः सन्ति। तत्र शब्दगता ग्राम्यता, अर्थगता ग्राम्यता, वाक्यगता ग्राम्यता, पदसन्धानगता ग्राम्यता। एतेषां समेषामेव उदाहरणानि अत्र उपस्थापितानि सन्ति। एवञ्च एतेषां समेषामेव ग्राम्यतायाः प्रकाराणां निराकरणस्य तत्र आग्रहः आचार्येण अत्र विधीयते। ग्राम्यतायाः निराकरणेन अर्थाश्रितं माधुर्यं बहु उपजन्यते, यतो हि ग्राम्यतायाः निराकरणे रसोपकारकता भवति। अन्ते आचार्योऽसौ विचारयति यत् केचन अत्यन्तं प्रसिद्धाः शब्दाः ग्राम्यतायाः वाचकाः न भवन्ति, यथा भगिनी, भगवती इत्यादयः शब्दाः। यद्यपि व्यञ्जनया एते अश्लीलार्थवाचकाः सन्ति, किन्तु एतेषां प्रयोगः सभ्यैः क्रियते सभ्यार्थप्रतिपादकत्वात्। अतएव एतेषाम् अश्लीलार्थवाचकता यदि व्यञ्जनया प्रतीयते तर्हि अत्र ग्राम्यता नोपजायते। अतएव एतेषां पदानां प्रयोगेण माधुर्यस्य हानिर्न भवति। इत्येते विषयाः अत्र विस्तरेण प्रतिपादिताः सन्ति। सम्पूर्णोऽप्येष पाठः माधुर्यगुणाश्रितः वर्तते। धन्यवादाः।